गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्नोतभिश्रीदसादनम् श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजयभिर्वाजनीमती दीनामवित्रीवतु श्रीमहासरस्वत्यै नमः। श्रीगुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। नोरीरिषोमापराधाः येन स्तपत्नापते भवन्त्विन्द्राग्निभ्यानो बाधामहेतान् वसवो रुद्रा आदित्यानुपरिस्वसम्मोग्रम् चेत्तारमिति राजमकृन् अर्वाञ्चमिन्द्रमृतो हवामहे योगो जिद्धनजति स्वजिज्जः इमन्नो यज्ञम् विहवेघ्रस्वास्य गुद्मो हरिवो मेदिनन्त्वा देवीम् वाचमुदनेन्त देवास्ताम् विश्वरूपाः पसवो वदन्ति सा नो इन्द्रेशमूर्जन्धुहाना धेनुर्वागस्मात् नपुदुष्टुतैतु अयम् मुहूर्तः सुमुहूर्तो अस्तु। एतत् सुमुहूर्तकाले सूर्याधीनानवानाम् ग्रहाणाम् अत्यन्तानुकूल्यता फलसिद्धिरस्तु शुभमस्तु। श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। दीप्यस्वजातवेदो निर्तिमम पशुपुश्च मह्यमावह जीवनम् च दिशो दिश दीपम् ज्योतिपरम् ब्रह्मा दीपम् ज्योतिजनार्दन सर्वपापहरे नित्यम् दीपराज नमोऽस्तुते। लक्ष्मीनारायण स्वरूप दीपदेवताभ्यो नमो नमः। प्रार्थनपूर्वक नमस्कारान् समर्पयामि। ओम् यस्य वो नाम रूपाभ्याम् या देवी सर्वमङ्गला तयोः संस्पन्नात् पुंसाम् सर्वतो जयमङ्गलम्। शुक्लाम्बरधरम् विष्णुम् सुवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तयेत्। तदेव लग्नम् सुदिनम् तदेव ताराबलम् चन्द्रबलम् तदेव विद्याबलम् दैवबलम् तदेव लक्ष्मीपते तेन्द्रियगुम् स्मरामि। यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूति ध्रुवाणि तिर्मतिर्मम स्मृते सकलकल्याणभाजनत्र जायते पुरुषस्तमजम् नित्यम् प्रजामि शरणम् हरिम् सर्वदा सर्वकार्येषु नास्ति तेषाम् मङ्गलम्। येषाम् हृदिस्थो भगवान् मङ्गलायतनम् रहि लाभस्तेषाम् जयस्तेषाम् कृतस्तेषाम् राघवः येषाम् इन्दीवरस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते। ओम् श्रीलक्ष्मीनारायणाभ्याम् नमः। उमामहेश्वराभ्याम् नमः। वाणीहिरण्यगर्भाभ्याम् नमः। सचीपुरन्दराभ्याम् नमः। अरुन्धती वसिष्ठाभ्याम् नमः। श्रीसीतारामाभ्याम् नमः। सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव इष्टदेवताभ्यो नमो नमः। कुलदेवताभ्यो नमो नमः। ग्रामदेवताभ्यो नमो नमः। सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः। शुभमस्तु। ओम् आचम्य ओम् केशवाय स्वाहा। ओम् नारायणाय स्वाहा। ओम् माधवाय स्वाहा। गोविंदाय नमः। विष्णुवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। वृषेकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। संकर्षणाय नमः। वासुदेवाय नमः। प्रद्युम्नाय नमः। अनिरुद्धाय नमः। पुरुषोत्तमाय नमः। मधोक्षराय नमः। नारसिंहाय नमः। अच्युताय नमः। जनार्दनाय नमः। उपेन्द्राय नमः। हरे नमः। श्रीकृष्णाय नमः। श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तो भूतविशाचा एते भवद्भाकाः एतेषामवरोधेन ब्रह्मकर्मसमारभे। उमापोज्योतिरसोमृतम् ब्रह्म भूर्भुवस्सवरोम्। यजमानस्य उपहत्त समस्त दुर्तक्षेद्वारा श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थम् शुभाभ्याम् शुभे सवमुहूर्ते श्री महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय प्रार्धे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुव्यप्रदेशे कृष्णा गोदावरीयोर्मध्यदेशे यजमानस्य आश्रित विप्रगृहे समस्त देवता ब्राह्मण हरिहर गुरुचन्द्र सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन
स्वस्ति श्री क्रोधिनाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे शुक्लपक्षे अद्य अष्टम्यां शुभवासरे भौमवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणविशेषविशिष्टायां शुभदितौ श्रीमान् श्रीमतः गोत्रः नामधेयः आत्रेयसगोत्रः गणेश शर्मा नामधेयः धर्मपत्न्याः धर्मपत्नी समेतस्य श्रीमान् श्रीमतः गोत्रोद्भवस्य आत्रेयसगोत्रोद्भवस्य गणेश शर्मा नामधेयस्य धर्मपत्न्याः भानुकोटेश्वरी नामधेयवत्याः यजमानस्य ज्येष्ठकुमार्याः श्रीदेवी नामधेयवत्याः यजमानस्य कनिष्ठकुमार्याः सर्वाणि नामधेयवत्याः यजमानस्य समाकृतस्य आत्रेयसगोत्रोत्याः श्रीलक्ष्मी नामधेयवत्याः यजमानस्य कुटुम्बानामायुष्यावृद्ध्यर्थं यजमानस्य गोत्रोद्भवस्य भारद्वासगोत्रोद्भवस्य लक्ष्मी श्रीनिवास शर्मा नामधेयस्य धर्मपत्न्याः पद्मजा नामधेयवत्याः यजमानस्य ज्येष्ठकुमारस्य चरन्ते सुब्रह्मण्य भास्कर कुमार चन्द्रहास शर्मा नामधेयस्य कनिष्ठकुमारस्य श्रीवेङ्कट श्रीहांस पूर्णपवन कुमार शर्मा नामधेयस्य यजमानस्य कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थम् अस्य यजमानस्य पुलिगोलगोत्रोद्भवस्य रमणरेड्डी नामधेयस्य चित्ता नक्षत्रे तुलारासो जातस्य दीप्ति नामधेयवत्याः पूर्वाभाद्रा नक्षत्रे मेनरासो जातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य नागरगोत्रोद्भवस्य बृन्दा नामधेयवत्या उत्तराभाद्रा नक्षत्रे मेनरासो जातवत्याः चन्द्रकुमारी नामधेयवत्याः यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य नागरगोत्रोद्भवस्य स्रवन्ती नामधेयवत्याः श्रवणा नक्षत्रे मकररासो जातवत्याः यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य श्रीवत्सगोत्रोद्भवस्य सतीश कुमार नामधेयस्य धनिष्ठा नक्षत्रे कुम्भरासो जातस्य स्वाति नामधेयवत्याः उत्तरफल्गुनी नक्षत्रे कन्यारासो जातवत्याः जयसाई सुखेत नामधेयस्य उत्तराषाढ़ा नक्षत्र जातस्य षण्मुख साई श्रीवत्स साकेत नामधेयस्य पूर्वाभद्रा नक्षत्र जातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थम् अस्य यजमानस्य हरिदसगोत्रोद्भवस्य वेंकट साई सेवन नामधेयस्य उत्तराभाद्रा नक्षत्रे मेनरासो जातस्य कौण्डिन्यस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थम् अस्य यजमानस्य कौण्डिन्यसगोत्रोद्भवस्य श्रीलतामूर्ति नामधेयवत्याः आश्लेषा नक्षत्रे कर्काटकरासो जातवत्याः यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थम् अस्य यजमानस्य वाल्मीकिगोत्रोद्भवस्य तरन्नामधेयस्य स्वाति नक्षत्रे तुलारासो जातस्य गायत्री अभिनिका नामधेयवत्या अश्विनी नक्षत्रे मेषरासो जातवत्याः अभिता नामधेयवत्या हस्ता नक्षत्रे कन्यारासो जातवत्याः महिता नामधेयवत्या मका नक्षत्रे सिंहरासो जातवत्याः यजमानस्य कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थम् अस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य आनन्दबाबु नामधेयस्य माधवी नामधेयवत्याः जयचन्द् नामधेयस्य पुनीत नामधेयस्य भारती कस्तूरी नामधेयवत्या यजमानस्य कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थम् अस्य यजमानस्य पाण्डवगोत्रोद्भवस्य साई अखिल आदित्या नामधेयस्य मृगशीर्षा नक्षत्रे वृषभासो जातस्य यजमानस्य कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थम् अस्य यजमानस्य भारद्वासगोत्रोद्भवस्य श्री साई लक्ष्मी कीर्ति नामधेयवत्याः ज्येष्ठा नक्षत्रे वृश्चिकरासो जातवत्याः यजमानस्य कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थम् अस्य यजमानस्य भारद्वासगोत्रोद्भवस्य वाणी वेदुला नामधेयवत्याः पुष्यमी नक्षत्रे कर्काटकरासो जातवत्याः वेंकटेश्वर नामधेयस्य हस्ता नक्षत्रे कन्यारासो जातस्य श्रीकर् नामधेयस्य पूर्वाभाद्रा नक्षत्रे मीनरासो जातस्य यजमानस्य कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थम् अस्य यजमानस्य वृद्धिचन्द्रगोत्रोद्भवस्य सत्यप्रकाश नामधेयस्य पुनर्वसु नक्षत्रे कर्काटकरासो जातस्य पद्मसौजन्या नामधेयवत्याः कुम्भा नक्षत्रे सिंहरासो जातवत्याः तन्वी नामधेयवत्याः स्वाति नक्षत्रे तुलारासो जातवत्याः रिया नामधेयस्य पूर्वाषाढ़ा नक्षत्रे धनुरासो जातवत्याः यजमानस्य कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थम् यजमानस्य हिन्नोलगोत्रोद्भवस्य सम्मिरेड्डी नामधेयस्य सुहासिनी नामधेयवत्याः रावती नक्षत्रे मेनरासो जातवत्याः श्रीहर्षिणी नामधेयवत्याः धनिष्ठा नक्षत्रे कुम्भरासो जातवत्याः शार्वाणी नामधेयवत्याः रेवती नक्षत्रे मेनरासो जातवत्याः यजमानस्य कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थम् अस्य यजमानस्य पंडितपालगोत्रोद्भवस्य श्रीरामराव नामधेयस्य वृश्चिके नक्षत्रे कर्काटकरासो
जातस्य यजमानस्य उमालक्ष्मी वेंकटरत्नलोकेश्वरी पापायम्मनामधीत्या वृत्तिका नक्षत्रजातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य शिवगोत्रोद्भवस्य वेंकटरत्नं नामधेयस्य ज्येष्ठा नक्षत्रजातस्य सुजातारत्नं नामधेयत्या धनिष्ठा नक्षत्रे मकरराशोजातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य पारिन्द्रगोत्रोद्भवस्य श्रीनिवास चैतन्या नामधेयस्य मकरनक्षत्रे सिंहराशोजातस्य रूपा नामधेयत्या स्वाति नक्षत्रे तुलाराशोजातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य भंसल गोत्रोद्भवस्य अवधेश भंसल नामधेयस्य अश्विनी नक्षत्रे मेषराशोजातस्य ऋत्तिका इनुमत्ती नामधेयत्याः उत्तरफल्गुनी नक्षत्रे जातवत्याः यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य भंसल गोत्रोद्भवस्य अजितेश भंसल नामधेयस्य अश्विनी नक्षत्रे मेषराशोजातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य भंसल गोत्रोद्भवस्य सुखपाल भंसल नामधेयस्य उषा भंसल नामधेयस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य अक्षत्रे गोत्रोद्भवस्य सुरेश नामधेयस्य रेवती नक्षत्रे मीनराशोजातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य सुशाल गोत्रोद्भवस्य अनन्तल वेंकटलिखिता नामधेयत्याः भरणी नक्षत्रे मेषराशोजातवत्याः यजमानस्य मणिकण्ठा नामधेयस्य भरणी नक्षत्रे मेषराशोजातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य पशुलेट गोत्रोद्भवस्य अभिलाष दत्ता नामधेयस्य रेवती नक्षत्रे मीनराशोजातस्य शीतलकिरण नामधेयत्या अश्विनी नक्षत्रे मेषराशोजातस्य श्री आराध्या नामधेयत्या यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य पक्षपाल गोत्रोद्भवस्य सुधीर नामधेयस्य शशिकला नामधेयत्याः साई तेज नामधेयस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य रुग्णवाल गोत्रोद्भवस्य अशोक कुमार नामधेयस्य राधिका नामधेयत्याः वंशी कृष्णा नामधेयस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य कश्यप गोत्रोद्भवस्य लावण्या सुप्रिया नामधेयत्या यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य देवभद्र ब्रह्मक्ष गोत्रोद्भवस्य रमेश कुमार नामधेयस्य आश्लेषा नक्षत्रे कर्काटकराशोजातस्य यजमानस्य कुमार्याः सूर्यसाई पूजिता नामधेयत्याः हस्ता नक्षत्रे कन्याराशोजातस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य परिष्यंग ब्रह्मस्य गोत्रोद्भवस्य जगन्नाथराव नामधेयस्य अश्विनी नक्षत्रे मेषराशोजातस्य वेंकटलक्ष्मी नामधेयत्या पूर्वाषाढा नक्षत्रे धनुर्राशोजातवत्याः मोहिनी अन्नपूर्ण पद्मावती नामधेयत्या पूर्वफल्गुनी नक्षत्रे जातवत्या अपूर्वसिंहराशोजातवत्या यजमानस्य कुटुम्बानां आयुष्याभिवृद्ध्यर्थं अस्य यजमानस्य गार्गस गोत्रोद्भवस्य भरतजानी नामधेयस्य गंगा भवानी जानी नामधेयस्य हेमा जानी नामधेयस्य जयजानी नामधेयस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य करिमल्ल गोत्रोद्भवस्य वेंकटरमण नामधेयस्य वीणा नामधेयत्याः प्रदीप नामधेयस्य पुष्पिता नामधेयत्याः राकेश नामधेयस्य यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य नल्लवेणु गोत्रोद्भवस्य सुभाषचंद्र नामधेयस्य ज्येष्ठा नक्षत्रे उच्चराशोजातस्य स्पंदना नामधेयत्याः उत्तरभाद्रा नक्षत्रे मीनराशोजातवत्याः यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य नागल गोत्रोद्भवस्य ममता नामधेयत्याः यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं अस्य यजमानस्य कश्यप गोत्रोद्भवस्य सतीश नामधेयस्य स्वाति नक्षत्रे तुलाराशोजातस्य हरिणी नामधेयत्याः चित्ता नक्षत्रे कन्याराशोजातवत्याः नैत्रं नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशोजातवत्याः यजमानस्य कुटुम्बानामायुष्याभिवृद्ध्यर्थं यजमानस्य भारद्वाज गोत्रोद्भवस्य शिवकुमार नामधेयस्य अनुराधा नक्षत्रे वृश्चिकराशोजातवत्याः जानकी नामधेयत्याः स्वाति नक्षत्रे तुलाराशोजातवत्याः सुप्रीति नामधेयत्याः स्वाति नक्षत्रे तुलाराशोजातवत्याः यजमानस्य कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं अस्य यजमानस्य रेचर्ल गोत्रोद्भवस्य रवितेजा नामधेयस्य यजमानस्य कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थम् अस्य यजमानस्य सहकुटुम्बानां सकल क्षेमस्थैर्य धैर्य वीर्य अभय आयु आरोग्य ऐश्वर्याभिवृद्ध्यर्थं सकल धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं सकल मनोवांछा मनोभीष्ट सिद्ध्यर्थं सकल श्रेयोभिवृद्ध्यर्थं समस्त सर्पदोष पितृदोष निवारण सिद्धि द्वारा संकल्पित सर्वकार्याणि दिग्विजयता सिद्ध्यर्थं समस्त चिंतित मनोरथ फलाप्त्यर्थं श्री परमेश्वरोद्दिश्य परमेश्वर प्रीत्यर्थं संकल्पिता सप्तविंशतिरात्मिक दीक्षा पूर्वक राहुग्रह केतुगण जपांगत्वेन राहुग्रह
केतुगणप्रीत्यर्थे तत्तदेवता मूलप्रकाशकमहामन्त्रजपाख्यं कर्म करिष्ये। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् प्रणो देवी ॐ महागणाधिपतये नमः। गणपतिप्रसादसिद्धिरस्तु। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती दीनामवित्रेयवतु। श्रीमहासरस्वत्यै नमः। महासरस्वतीप्रसादसिद्धिरस्तु। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। गुरुकटाक्षसिद्धिरस्तु। आसुच्चेन वर्तमानवेशेन प्रमुख्यञ्च हिरण्ययेन सौतारधेन देवो याति भुवनानि पश्यन्नु। ॐ अग्निन्दूतं वृणीमहे होतारं विश्ववेदसम् अस्य सुकृतं कद्रुद्राय प्रतिवेदसेमिष्टमाय कव्यसे वोचेन वसन्तमागं हृदे अधिदेवता प्रत्यदेवता सहित सूर्यग्रहप्रसादसिद्धिरस्तु। ॐ आप्याय स्वसमेकुते विश्वतः सोम विष्णेयं भवा वाजस्य सङ्घते अप्सुमे सोमो ब्रवीदन्त विश्वाहेशय अग्निं च विश्वसम्भवमापश्य विश्ववेष्टिः गौरी विमाय सदनां रक्षति एकपदी द्वपदी सा चतुष्पदी अष्टापदी नवपदी बभूषी सहस्राक्षरा प्रमेयमन् अधिदेवता प्रत्यदेवता सहित चन्द्रग्रहप्रसादसिद्धिरस्तु। ॐ अग्निर्मूर्धादेव कगद्मध्यपृथिव्या अयम् अपागुम्रेता घुंसजिन्मति स्योना पृथिवी भवानक्षरान् वेसनि यच्चानसमसप्रदाः क्षेत्रस्य प्रतिनावेगम् इत्येने वदयामसि गामस्वं वो षट्नवा सौण्डातिदृशे अधिदेवता प्रत्यदेवता सहिता अंगारकग्रहप्रसादसिद्धिरस्तु। ॐ उद्भुत्यस्वाग्ने प्रतिजागृहेर्मिष्टा भूत्ये सकं सुजेथामयिञ्च पुनः कृण्वग्स्त्वाद्रं युवान्वादागुंसि त्वैदन्तमिदम् इदं विष्णुर्विचक्रमे त्रेधा निददेवदम् समूढमस्य पागुंसुरे सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वदावृत्वात्यदिष्टद्विसाङ्गुलम् अधिदेवता प्रत्यदेवता सहिता बुधग्रहप्रसादसिद्धिरस्तु। ॐ बृहस्पते तैतरीयुर्हाद्युमभ्यभागकृतमज्जनेषु यद्गीतेच्छवसत्तप्रजातस्मात् द्रविणं देहि चित्रम् ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषीमसृचो वेन आवह समुत्नीयात्मास्तविष्टा सतश्च यो नमस्तश्च विवः इन्द्रं वो विश्वस्वामहेजनेभ्यः अस्माकमस्तु केवलः अधिदेवता प्रत्यदेवता सहिता बृहस्पतिग्रहप्रसादसिद्धिरस्तु। ॐ शुक्रन्ते यद्युदन्ते यद्विषरूपे हनि द्योरिवासि विश्वाहि मायावसस्वभावो बध्नाते पुरुषन्निहरातिरस्तु। इन्द्राणी मासुनारि सुपत्नी महर्स्रवम् अह्यस्या पञ्चनरसामर्ते पतिः इन्द्रमरुत्वा हेपाहि सोमम् विलासार्यातपवस्तुतस्य तव प्रणीति तव सूरसर्मन्ना वासन्ति कवयस्यज्ञाः अधिदेवता प्रत्यदेवता सहित शुक्रग्रहप्रसादसिद्धिरस्तु। ॐ समग्निरग्निष्करश्चन्नस्तमसूर्यः संवातो वात्वरपापस्वतः यमाय सोमगुं सुदेवाय सूताभिः यमगुं यज्ञो गच्छतिघ्नदूतोऽलङ्कृतः प्रजापतेन त्वदेतानन्यो विश्वाजातानि तथा बभूव यत्कामास्ते जुहुमस्तन्नोऽस्तु वैद्युस्यामपतयोरेना अधिदेवता प्रत्यदेवता सहित श्रेष्ठग्रहप्रसादसिद्धिरस्तु। ॐ कयानश्चित्र आभवतु दीसदा सखा कयासिष्टया वृता आ इन्दो पृच्छन् मातरं पुनः पितरं च प्रेंसुवः नमोऽस्तु सर्पेभ्यो एके च पृथिवीमनो एन्तरिक्षे दुतेभ्यः सर्पेभ्यो नमः अधिदेवता प्रत्यदेवता सहित राहुग्रहप्रसादसिद्धिरस्तु। ॐ केतुं कृण्वन्नकेतवेपेशमर्यापेहसे संशद्धजायनाः सचित्रचित्रं चटियन्तमस्मै चित्रक्षत्रचित्रतमं वयोधान् चन्द्रङ्गैं पुरवीरं बृहन्दन्द्राभुन्ते वस्वा ब्रह्मादेवानां पदवी कवीनामृतानां सियनो वृद्धानागस्तुर्वणानागस्सोमपौत्रमत्येधे बन्नु अधिदेवता प्रत्यदेवता सहित केतुगणप्रसादसिद्धिरस्तु। ॐ भूर्भुवस्सुत्रयं जामहे सुगन्धिं पुष्टिवर्धनम् उर्वारको बन्धनान् मृक्षो अनुक्षीयमामृतात् अपमृक्षमपक्षदमुपेद सर्वं दहि तदानाग्नावहराविष्पोषणं सहस्रणम् परं मृक्षु अनुप्रेह्यबन्धानिस्तो स्मृतो देवयानात् चक्षुष्मते स्मृते ते ब्रवीमानप्रयागम्रेरिषो मोतगीतान् मृक्षुत्रयप्रसादसिद्धिरस्तु। ॐ आयुग्नाग्ने हौषोदशानामृतप्रदीको भृतियो निधेधि घृतं पीत्वा मृचारगव्यं पितेयोत्रं भ्रक्षताधिवम्। ॐ आयुर्देवता प्रसादसिद्धिरस्तु। ॐ इन्द्रं वो विश्वस्वामहेजनेभ्यः
अस्माकमस्तु केवलः ओम इंद्रादि दिक्पालक देवता प्रसाद सिद्धिरस्तु ओम श्री लक्ष्मी नारायणाभ्यां नमः श्री लक्ष्मी नारायण प्रसाद सिद्धिरस्तु ओम उमा महेश्वराभ्यां नमः उमा महेश्वर प्रसाद सिद्धिरस्तु ओम वाणी हिरण्यगर्भाभ्यां नमः वाणी हिरण्यगर्भ प्रसाद सिद्धिरस्तु सर्वदेवताये नमो नमः सर्वदेवता प्रसाद कटाक्ष सिद्धिरस्तु ओम तदंग संकल्प राहुग्रह देवता प्रीत्यर्थे राहुग्रह मूल प्रकाशक महामंत्र जप विनियोगः ओम राहुरिष्टे संप्राप्ते राहु जपान्यकार्ये राहुध्यानं प्रपच्यामि चक्षुपीडोपशान्तयेत् अर्धकायं महावीरं चन्द्रादित्यमूर्धनं सिद्धिकाकर्मसम्भूतं तं राहुं प्रणमाम्यहम् गन्धुतिकीर्त्वात्मने राहुग्रह देवतायै नमो नमः गन्धं प्रकल्पयामि तं आकाशत्वात्मने राहुग्रह देवताभ्यो नमो नमः पुष्पं प्रकल्पयामि तं वायुतत्वात्मने राहुग्रह देवतायै नमो नमः धूपं प्रकल्पयामि तं देशतत्वात्मने राहुग्रह देवतायै नमो नमः दीपं प्रकल्पयामि तं अमृतत्वात्मने राहुग्रह देवतायै नमो नमः अमृतोपहारनिवेदनं प्रकल्पयामि संसर्वत्वात्मने राहुग्रह देवताभ्यो नमो नमः ताम्बूलादि सर्वोपचार पूजां प्रकल्पयामि ओम कया नक्षत्रा भूतुदी सदा प्रत्यस्यका कया शिष्टया उदा आयंगो प्रचन कमलसन मात्रं पुनः पितरं जपयन् सुभः नमो सर्पेभ्यो एके च ध्रीमनु ये अंतरिक्षे दिव्येभ्य सर्पेभ्यो नमः ओम कया नक्षत्रा भूतुदी सदा प्रत्यस्यका कया शिष्टया उदा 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 कया नक्षत्रा भूतुदी सदा प्रत्यस्यका कया शिष्टयावतां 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 कया नक्षत्रा भूतुदी सदा कया शिष्टयावतां कया नक्षत्रा कया शिष्टयावतां कया नक्षत्रा भूतुदी सदा प्रत्यस्यका कया शिष्टयावतां
ओम राहु ग्रह प्रसाद सिद्धिरस्तु आयंगो विष्णुटकदसनं मातरं मनः पितरं जपे शुभः अधिदेवतांगोभ्य प्रसाद सिद्धिरस्तु नमो स्वस्तेभ्यो एकेदभिमनो ये अंतरिक्षेदितेभ्य सर्पेभ्यो नमः वृक्षदेवतां सर्पाय प्रसाद सिद्धिरस्तु सर्पेभ्य प्रसाद सिद्धिरस्तु ओम अधिदेवता प्रत्यदेवता सहित राहु ग्रह प्रसाद सिद्धि द्वारा समस्त सर्पदोष पितृदोष निवारण सिद्धिरस्तु तथास्तु। ओम केत्वरिष्टे संप्राप्ते केतुद्यमान्तकाये केतुध्यानं प्रवक्ष्यामि ज्ञानपीडोपशान्तयेत्। ओम पराशपुष्पमङ्कासं तारक अग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं नं पृथ्वीतत्त्वात्मने केतुगणदेवतायै नमो नमः गन्धं प्रकल्पयामि अम्माकाशतत्त्वात्मने केतुगणदेवतायै नमो नमः पुष्पं प्रकल्पयामि यं वायुतत्त्वात्मने केतुगणदेवतायै नमो नमः धूपं प्रकल्पयामि तं तेजस्तत्त्वात्मने केतुगणदेवतायै नमो नमः दीपं प्रकल्पयामि वं अमृतत्वात्मने केतुगणदेवतायै नमो नमः अमृतोपहारनिवेदनं प्रकल्पयामि संसर्वतत्त्वात्मने केतुगणदेवतायै नमो नमः ताम्बूलादिसर्वोपचारपूजां प्रकल्पयामि नमः गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। ओम तेदं ब्रह्मण्डकेतवेशो प्रजापेधसे संसद्भजायुधाः सचित्रचित्रं चतयन्तमस्मै चित्रक्षत्रचित्रकं वयोधान् चन्द्रन्द्रैं पुरवीरं ध्रुवन्द्राभिन्कैवस्व ब्रह्मादेवानां पदवीकवीनाक्षत्राणामैषमृगाणां सेनारुद्रानागसुतर्वणानागसो गौतमतीर्थे ओम केतुं ब्रह्मण्डकेतवेशो प्रजापेधसे संसद्भजायुधाः केतुं ब्रह्मण्डकेतवेशो प्रजापेधसे संसद्भजायुधाः केतुं ब्रह्मण्डकेतवेशो प्रजापेधसे संसद्भजायुधाः ओम केतुं ब्रह्मण्डकेतवेशो प्रजापेधसे संसद्भजायुधाः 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 ओम केतुं ब्रह्मण्डकेतवेशो प्रजापेधसे संसद्भजायुधाः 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 ओम केतुं ब्रह्मण्डकेतवेशो प्रजापेधसे संसद्भजायुधाः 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 केतुं ब्रह्मण्डकेतवेशो प्रजापेधसे केतुं ब्रह्मण्डकेतवेशो प्रजापेधसे संसद्भजायुधाः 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 केतुं प्रजापेधसे
शंशद्भ्यायदानः ओम केतुगणप्रसादसिद्धिरस्तु ओम सचित्रलिप्तं चतयन्तमस्मै चित्रक्षत्रचतुर्मं वयोधां चन्द्रं रयिं प्रवीरं बृहन्द्राविमुदयव स्वाहा चित्रगुप्तप्रसादसिद्धिरस्तु ओम ब्रह्मादेवानां पदवीकवीनां शुक्रानामेष मृगानां सेनरुद्रानागस्तुर्वणानागसोमरूपमत्यदेवन्नु प्रत्यदेवतां ब्रह्मप्रसादसिद्धिरस्तु अधिदेवता प्रत्यदेवता हृतकेतुगणप्रसादसिद्धिद्वारा चिन्तितमनोरथफलावाप्तिरस्तु तथास्तु ओम अनेन राहुग्रह केतुगणदेवता सम्पूर्णकटाक्षवीक्षणासिद्धिद्वारा सेजमानस्य सङ्कल्पितचिन्तितमनोरथफलावाप्तिद्वारा सर्वत्र दिग्विजयता सिद्धिरस्तु तथास्तु सच्चास्तन्तेजमानस्य कामाः स्वस्ति प्रजाभ्यां परिपालयन्तां न्यायेन भाग्येन महिं महिषा गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु।